सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सप्तमं दशकमध्येतुम् आरभामहे। अस्मिन् दशके हिरण्यगर्भोत्पत्तिः, ब्रह्मणः तपः, वैकुण्ठदर्शनम् इत्येतेषां वर्णनमस्ति। भागवते द्वितीये स्कन्धे नवमाध्यायस्य सङ्ग्रहः अस्ति। अत्र दशके शार्दूलविक्रीडितवृत्तम्। प्रथमः श्लोकः। एवं देवचतुर्दशात्मकजगद्रूपेण जातः पुनस्तस्य ऊर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकं योऽभूत् स्फीतरजोविकारविकसन्नानासिसृक्षारसः। पदच्छेदः। एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्य ऊर्ध्वं खलु सत्यलोकनिलये जातः असि धाता स्वयं यं शंसन्ति हिरण्यगर्भम् अखिलत्रैलोक्यजीवात्मकं यः अभूत् स्फीतरजोविकारविकसन्नानासिसृक्षारसः। अन्वयः। हे देव, एवं चतुर्दशात्मकजगद्रूपेण जातः त्वं पुनः तस्य ऊर्ध्वं खलु सत्यलोकनिलये धाता जातः असि यम् अखिलत्रैलोक्यजीवात्मकं हिरण्यगर्भं शंसन्ति यः स्फीतरजोविकारविकसन्नानासिसृक्षारसः अभूत्। षष्ठे दशके भगवतः विराडाह्वयस्य स्थूलशरीरस्य तत्तदवयवभेदकल्पनाप्रकारः वर्णितः। अग्रे देवासुरनरतिर्यगादिभेदेन नानाविधां सृष्टिं वर्णयिष्यति। आदौ तदनुरूपशरीरपरिग्रहादिप्रकारमाह। हे देव, हे प्रकाशमानस्वरूप, कथमुच्यते? मायया अनावृतत्वात्, मायाच्छादनराहित्यात् प्रकाशमान। अनेन संबोधनेन भगवतः सर्गविधानानुकूलशरीरपरिग्रहादिना न संसारबन्धः इति द्योत्यते। सर्गविधिभिः भगवतः बन्धः न सञ्जायते इति। अर्थात् सृष्टिकर्म करोति चेदपि तेन कर्मणा भगवतः बन्धनं न भवति इति। न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। पुनः न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति खलु। दिव धातोः क्रीडा इत्यर्थोऽपि अस्ति। देव इत्यस्य तस्मिन् अर्थे विचिन्तनं कुर्वन्ति आचार्याः। कथमिति चेत् विराट् स्वरूपं त्रिगुणात्मकं, ब्रह्मस्वरूपं हिरण्यगर्भस्वरूपं सत्वरजो गुणान्वितं सूक्ष्मं च, वैकुण्ठमूर्तिः भगवान् विष्णुः सत्वगुणान्वितः, परब्रह्म निर्गुणब्रह्म। एवं बहुधा क्रीडन्तं भगवन्तं देव इति संबोधनेन सूचयति। हे देव, एवं उक्तप्रकारेण पूर्वोक्तरीत्या चतुर्दशात्मकजगद्रूपेण, चतुर्दश आत्मानः यस्य तत् च जगच्च तद्रूपेण, अतलवितलादि चतुर्दशभुवनस्वरूपेण, पातालादि चतुर्दशभुवनस्वरूपेण
पञ्चमे दशके वयम् अधीतवन्तः ननु देवाः इन्द्रियगणाः भूतगणाः च जाताः। त्वं भगवान् अमूनि तत्त्वानि आविशन् तेषु चेष्टाशक्तिम् उदीर्य तानि घटयन् हैरण्यम् अण्डं व्यधाः। पुनः तदण्डं निर्भिन्दन् 14 जगद्रूपं विराडाह्वयम् अकृथाः। निःशेषजीवात्मकः सः त्वं पुनः साहस्रैः करपादमूर्ध्वनिवहैः निर्भातः असि इति। एवं 14 जातः परिणतः त्वं विराट्पुरुषः भगवान् विष्णुः पुनः अनन्तरं स्वयं स्वेच्छया तस्य ऊर्ध्वं विराट्पुरुषस्य जगन्मयशरीरस्य तव जगन्मयशरीरस्य भगवतः विष्णोः ऊर्ध्वम् उपरि 14 लोकानाम् उपरि खलु अयं प्रसिद्धो। तस्य ऊर्ध्वं खलु सत्यलोकनिलये सत्यलोकाख्ये स्थाने आस्पदे षष्ठे दशके तृतीये श्लोके उक्तम्। ग्रीवामहस्तव मुखञ्च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् इति। समस्तमयस्य तव शिरः सत्यं सत्यलोकः इति ज्ञातम्। तस्मिन् सत्यलोके धाता ब्रह्मा ब्रह्मरूपेण सृष्टिकर्तृरूपेण जातः उत्पन्नः असि। त्वम् उत्पन्नः ब्रह्मणः रूपं स्वीकृतवान् इत्यर्थः। विराट्पुरुषस्य शिरसि सत्यलोके सृष्टिकर्तृरूपेण त्वं जातः। तस्य धातुः ब्रह्मणः नामान्तरम् आह अन्यत् नाम आह तं हिरण्यगर्भं शंसन्ति इति। यं धातारं सत्यलोकनिलये सृष्टिकर्तृरूपेण जातं हिरण्यगर्भं हिरण्यगर्भनामानं शंसन्ति कीर्तयन्ति। कीदृशं हिरण्यगर्भं शंसन्ति? वैशिष्ट्यं सूचयति अखिलत्रैलोक्यजीवात्मकम्। अखिलाः त्रैलोक्ये ये जीवाः आत्मा स्वरूपं यस्य तं यद्वा अखिलाः सकलाः लोकत्रयेऽपि वर्तमानाः ये जीवाः तेषाम् अन्तरात्मस्वरूपं पञ्चप्राणमनोबुद्धि दशेन्द्रियगणात्मक सूक्ष्मशरीरसमष्टि उपाधिकम् इति यावत्। सूक्ष्म समष्ट्या हिरण्यगर्भपदवाच्यः इति भावः। यतः अखिलत्रैलोक्यस्य विराजः जीवः पञ्चप्राणमनोबुद्धि दशेन्द्रियगणात्मक लिङ्गशरीर समष्टि अभिमानी तदात्मकं तत्स्वरूपम्। उदाहरणार्थं कश्चन महान् वृक्षः, तस्य वृक्षस्य बहूनि पर्णानि सन्ति, शाखोपशाखाः सन्ति। वृक्षः कुतः जातः? अंकुरतः खलु। अंकुरः तस्य कारणम्। तस्मिन् अंकुरे शाखाः न सन्ति, पर्णानि अपि न सन्ति। तथापि तस्मात् अंकुरात् महान् वृक्षः जायते। यथा स्थूलः वृक्षः सूक्ष्मात् अंकुरात् तथा 14 जगद्रूपं हिरण्यगर्भतः जायते अखण्ड समष्टि स्वरूपम्। सर्वचराचराणाम् अखिल समष्टिरूपः ब्रह्मा। हिरण्यगर्भं हिरण्यगर्भनामानं शंसन्ति कीर्तयन्ति। शंसुस्तुतौ इत्यस्मात् लट्लकारे परस्मैपदे प्रथमपुरुषबहुवचनं रूपम्। यं धातारं हिरण्यगर्भं शंसन्ति। के शंसन्ति? शास्त्रविदः शंसन्ति इति बोध्यम्। हिरण्यगर्भ समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् इति ऋग्वेदे हिरण्यगर्भ सूक्ततः।
यः हिरण्यगर्भनामा स्फीतरजोविकारविकसन्नानासिसृक्षारसः अभूत्। स्फीतरजोविकारविकसन्नानासिसृक्षारसः। स्फीताः ये रजोविकाराः तैः विकसन्त्यः नानासिसृक्षाः तत्र रसः आसक्तिः आग्रहः यस्य सः। स्फीतैः प्रवृद्धैः रजसः रजोगुणस्य विकारैः कार्यभूतैः भेदबुद्ध्युपकारबुद्धिरागद्वेषादिभिः विकसन्त्यः आविर्भवन्त्यः नानासिसृक्षाः देवासुरतिर्यं नरादिभेदेन नानाविधान् प्राणिनः स्रष्टुम् इच्छाः तासु तत्परः। वयं जानीमः सत्त्वगुणस्य वर्धनेन ज्ञानं वर्धते, रजोगुणस्य आधिक्येन सृष्टिवासना, तमोगुणस्य आधिक्येन अज्ञानं च इति। अत्र स्फीतरजोविकाराः, अतः रजोगुणाधिक्यं सृष्टिकर्मणि ब्रह्माणं प्रेरयति। रजोगुणाधिक्यात् धाता सिसृक्षुः अभूत् अभवत्। भगवान् त्रिगुणात्मकं स्थूलं विराट् स्वरूपं स्वीकृतवान्। अनन्तरं सत्वरजो गुणान्वितं सूक्ष्मं ब्रह्मस्वरूपं स्वीकृतवान्। स्थूलसूक्ष्मक्रमेण प्रथमं त्रिगुणात्मके विराट् रूपे मनः प्रणिधाय तत्र स्थिरं सत्, द्विगुणात्मके हिरण्यगर्भस्वरूपे, ततः परं सत्त्वेकगुणे वैकुण्ठवासिस्वरूपे, ततश्च निर्गुणे सूक्ष्मे परब्रह्मणि प्रवेश्य निरतिशय आनन्दलाभेन कृतकृत्यतामेतीति बोध्यम्। एवम् अतल वितलादि चतुर्दश भुवनस्वरूपेण परिणतः विराट् रूपः भगवान् विष्णुः अनन्तरं चतुर्दशलोकानां मध्ये उपरि वर्तमाने सत्यलोके ब्रह्मणः रूपं स्वीकृतवान्। अखिलजीवानाम् अन्तरात्मभूतं तमेव शास्त्रविदः हिरण्यगर्भः इति कीर्तयन्ति। सः देवासुरतिर्यङ्नरादिभेदेन नानाविधानां प्राणिनां सृष्टौ तत्परः अभवत् इति सारः। एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनस्तस्य ऊर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकं योऽभूत् स्फीतरजो विकारविकसन्नानासिसृक्षारसः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।